श्रीरामाष्टोत्तरशतनामावळि ॐ श्रीरामाय नमः ॐ रामभद्राय नमः ॐ रामचन्द्राय नमः ॐ शाश्वताय नमः ॐ राजीवलोचनाय नमः ॐ श्रीमते नमः ॐ राजेन्द्राय नमः ॐ रघुपुङ्गवाय नमः ॐ जानकीवल्लभाय नमः ॐ जैत्राय नमः ॐ जितामित्राय नमः ॐ जनार्दनाय नमः ॐ विश्वामित्रप्रियाय नमः ॐ दान्ताय नमः ॐ शरणत्राणतत्पराय नमः ॐ वालिप्रमथनाय नमः ॐ वाग्मिने नमः ॐ सच्चवाचे नमः ॐ सच्चविक्रमाय नमः ॐ सच्चव्रताय नमः ॐ व्रतधराय नमः ॐ सदाहनुमदाश्रिताय नमः ॐ कोसलेयाय नमः ॐ खरध्वं सिने नमः ॐ विराधवधपण्डिताय नमः ॐ विभीषणपरित्रात्रे नमः ॐ हरकोदण्डखण्डनाय नमः ॐ सप्तसालप्रभेत्रे नमः ॐ दशग्रीवशिरोहराय नमः ॐ जामदज्ञमः दर्पदळनाय नमः ॐ ताटकान्तकाय नमः ॐ वेदान्तसाराय नमः ॐ वेदात्मने नमः ॐ भवरोगस्य भेषजाय नमः ॐ दूषणत्रिहन्त्रे नमः ॐ त्रिमूर्तये नमः ॐ त्रिगुणात्मकाय नमः ॐ त्रिविक्रमाय नमः ॐ त्रिलोकात्मने नमः ॐ पुण्यचारित्रकीर्तनाय नमः ॐ त्रिलोकरक्षकाय नमः ॐ धन्विने नमः ॐ दण्डकारण्यकर्तनाय नमः ॐ महल्याशापशमनाय नमः ॐ पितृभक्ताय नमः ॐ वरप्रदाय नमः ॐ जितक्रोधाय नमः ॐ जितामित्राय नमः ॐ जगद्गुरवे नमः ॐ क्षवानरसङ्घातिने नमः ॐ चित्रकूटसमाश्रयाय नमः ॐ जयन्तत्राणवरदाय नमः ॐ मित्रापुत्रसेविताय नमः ॐ सर्वदेवादिदेवाय नमः ॐ मृतवानरजीवनाय नमः ॐ मायामारीचहन्त्रे नमः ॐ महादेवाय नमः ॐ महाभुजाय नमः ॐ सर्वदेवस्तुताय नमः ॐ सौम्याय नमः ॐ ब्रह्मण्याय नमः ॐ मुनिसंस्तुताय नमः ॐ महायोगिने नमः ॐ महोदाराय नमः ॐ सुग्रीवेप्सितराजदाय नमः ॐ सर्वपुण्याधिकफलाय नमः ॐ स्मृतसर्वाघनासनाय नमः ॐ आदिपुरुषाय नमः ॐ परमपुरुषाय नमः ॐ महापुरुषाय नमः ॐ पुण्योदयाय नमः ॐ दयासाराय नमः ॐ पुराणाय नमः ॐ पुरुषोत्तमाय नमः ॐ स्मितवक्त्राय नमः ॐ मितभाषिणे नमः ॐ पूर्वभाषिणे नमः ॐ राघवाय नमः ॐ अनन्तगुणगम्भीराय नमः ॐ धीरोदात्तगुणोत्तमाय नमः ॐ मायामानुषचारित्राय नमः ॐ महादेवादिपूजिताय नमः ॐ सेतुकृते नमः ॐ जितवाराशये नमः ॐ सर्वतीर्थमयाय नमः ॐ हरये नमः ॐ श्यामाङ्गाय नमः ॐ सुन्दराय नमः ॐ सूराय नमः ॐ पीतवाससे नमः ॐ धनुर्धराय नमः ॐ सर्वयज्ञाधिपाय नमः ॐ यज्वने नमः ॐ जरामरणवर्जिताय नमः ॐ शिवप्रतिष्ठात्रे नमः ॐ सर्वावगुणवर्जिताय नमः ॐ परमात्मने नमः ॐ परस्मै ब्रह्मणे नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ परस्मै ज्योतिषे नमः ॐ परस्मै धाम्ने नमः ॐ पराकाशाय नमः ॐ परात्पराय नमः ॐ परे नमः ॐ पारगाय नमः ॐ पाराय नमः ॐ सर्वदेवात्मकाय नमः ॐ पराय नमः इति रामाष्टोत्तरशतनामावली समाप्तः